राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानविचेतसः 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 चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं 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 चैव प्रकृतिं चैव मोहिना मोघासा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता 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 मोघासा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव
प्रकृतिं मोहनिंसिता मोघासा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहनिंसिता मोघासा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता मोघासा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजन्त्यन्यन्यमनसो भजन्त्यनन्यमनसो भजन्त्यनन्यमनसो भजन्त्यन्यन्यमनसो भजन्त्यनन्यमनसो भजन्त्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् मोघा महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजन्त्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजन्त्यन्यन्यमनसो भजन्त्यनन्यमनसो भजत्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजत्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजत्यन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् महात्मानस्तु मां पार्थ महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः देवीं प्रकृतिमाश्रिताः भजन्तन्यन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् ज्ञात्वा भूतादिमव्ययम् साथ में महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजत्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् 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 महात्मानस्तु मां पार्थ
देवीं प्रकृतिमाश्रिताः भजन्त्यन्यन्यमनसो ज्ञात्वा भूतादिमव्ययां महात्मानस्तु मां पार्थ दैवे प्रकृतिमाश्रिताः भजन्त्यन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययां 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 महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सतं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या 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 नित्ययुक्ता उपासते नित्ययुक्ता उपासते नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नमन्तश्च
मां भक्त्या नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते सततं कीर्तयन्तो मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते साथ में सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या सततं कीर्तयन्तो मां यतन्तस्य दृढव्रताः नमस्यन्तस्य मां भक्त्या उपासते
सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यतन्तो मामुपासते यजन्तो मामुपासते यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चापन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये यज्ञेन चापन्ये यजन्तो मामुपासते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं बहुधा विश्वतो मुखा साथ में ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखा ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन
बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते येन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्व ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखं अहं कर्तुरहं यज्ञः अहं क्रतुरहं यज्ञः अहं कर्तुरहं यज्ञः अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् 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 स्वदाहमौषधम् मन्त्रोऽहमहमेवाज्यम् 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 अहम् अग्निरहं हुतम् अहम् अग्निरहं हुतम् महमग्निरहं हुतम् अहम् अग्निरहं हुतम् महमग्निरहं हुतम् महमग्निरहं हुतम् मन्त्रोऽहमहमेवाज्य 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 महमग्निरहं हुतम् महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतम् महमग्निरहं हुतम् महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महरग्निरहं हुतम् महरग्निरहं हुतम् महमग्निरहं हुतम् मन्त्रो महममेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः अहं क्रतुरहं यज्ञः स्वदाहमहमौषधम् स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः अहं क्रतुरहं
क्रतुरहं यज्ञः स्वधाहमहमौषधम् स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं महमग्निरहं हुतं साथ में अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं अहं कर्तुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं स्वधाहमहसदं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतं अहं क्रतुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् महरग्नहं हुतम् अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतं। दूसरी लाइन में मंत्रो मह एवं आज्यम अहम अग्नि रहम हुतम। संधि विच्छेद इतना है। मंत्रो महमह में व्याज्यम मंत्रो में वाज्यम अहम अग्निरहम हुतम अहम अग्निरहं हुतं अहम अग्निरहम हुतम। अग्नि अहम दोबारा भी होगा। मंत्रो महमह में वाज्यम मंत्रो महमहमे वाज्यम अहम अग्नि अहम सुख हुतम अहम अग्निरहं हुतं अहम हुतम अहम अग्निरहं हुतं मंत्रो महम में वाज्यम मन्त्रोऽहमहमे वाज्यम अहम अग्नि अहम हुतम अहम अग्निरहं हुतं मंत्रो महमह में वाज्यम मन्त्रोऽहमहमे वाज्यम अहम अग्नि अहम हुतम अहम अग्निरहं हुतं अहम कर्तुरहं यज्ञः अहम क्रतुरहं यज्ञः स्वधाहमहमौषधम् स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतं मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतं मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अग्निरहं हुतं अहं कर्तुरहं यज्ञः अहम क्रतुरहं यज्ञः स्वधाहमहमौषधम् स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतं साथ में अहं कर्तुरहं यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् अहं कर्तुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम अग्निरहं हुतं अहम क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम अग्निरहं हुतं अहम क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम अग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम अग्निरहं हुतम् अहम क्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्य अहम अग्निरहं हुतम्
अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्य अहमग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् अहं कर्तुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्य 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 अहमग्निरहं हुतम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतो पिताहमस्य जगतो पिताहमस्य जगतो पिताहमस्य जगतो माता धाता पितामहा माता धाता पितामह माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार वेद्यं पवित्रम् ओङ्कार वेद्यं पवित्रम् ओङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च ऋक्षामायजुरेव च ऋक्सामायजुरेव च पिताहमस्य जगतो हमस्य जगतो माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रम् ओङ्कार संजीव विच्छेद करेंगे तो पवित्रम ओंकार वेद्यं पवित्रम ओंकार वेद्यं पवित्रम् ओङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च पिताहमस्य जगतो हमस्य जगतो माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार वेद्यं पवित्रम ओंकार वेद्यं पवित्रम् ओङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च पिताहमस्य जगतो पिताहमस्य जगतो माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च पिताहमस्य जगतो पिताहमस्य जगतो माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च पिताहमस्य जगतो पिताहमस्य जगतो माता धाता पितामहा माता धाता पितामह वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च ऋक्सामायजुरेव च साथ में पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षा पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह
वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्र ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च तामः माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो माता धाता पितामहा वेद्यं पवित्रमोङ्कार ऋक्षामायजुरेव च पिताहमस्य जगतो
माता धाता पितामहा वेद्यं पवित्रमोङ्कार भिक्षामाजन गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृत् निवासः शरणं सुहृत् निवासः शरणं सुहृत् निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् शरणं सुहृत् प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृत् निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् शरणं सुहृत् प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृत् निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृत् निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् निधानं बीजमव्ययम् साथ में गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं
गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां गतिर्भर्ता प्रभो साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययां तपाम्यमहं वर्षं तपाम्यहं वर्षं तपाम्यमहं वर्षं तपाम्यहमहं वर्षं तपाम्यमहं वर्षं तपाम्यहमहं वर्षं तपाम्यहमहं वर्षं म्यहमहं वर्षं तपाम्यहमहं वर्षं तपाम्यहमहं वर्षं तपाम्यहं वर्षं तपाम्यहमहं तपामि अहम अहम वर्षम। ठीक है। निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन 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 हमर्जुन तपाम्यहमहं वर्षं तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन सदसच्चाहमर्जुन तपाम्यमहं वर्षं अपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च
सदसच्चाहमर्जुन साथ में तपाम्यमहं वर्षं निगृह्णाम्य सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन हमर्जुन तपाभ्यहमहं वर्षं निगृह्णाम्युत्सृजामि च सदसच्चाहमर्जुन तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च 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 सदसच्चाहमर्जुन तपाम्यमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तपाम्यहमहं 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 वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपः पूतपापा त्रैविद्या मां सोमपः पूतपापा त्रैविद्या मां सोमपः पूतपापा त्रैविद्या मां सोमपः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपः पूतपापा त्रैविद्या मां सोमपः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान्
त्रैविद्यामां सोमपापूतपापा त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा सर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् अश्नन्ति दिव्यान् दिवि देवभोगान् साथ में त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् त्रैविद्यामां सोमपापूतपापा यज्ञेरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यवासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्यामां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम्
अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् त्रैविद्या मां सोमपापूतपापा यज्ञेरिष्टा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् ते तं भुक्त्वा स्वर्गलोकं विशाल ते तं भुक्त्वा स्वर्गलोकं विशालम् स्वर्गलोकं विशाल क्षीणे पुण्ये मर्त्यलोकं विशन्ति क्षीणे पुण्ये एवं त्रयी धर्ममनुप्रपन्ना एवं त्रये धर्मममुप्रपन्नात् गतागतं कामकामा लभन्ते तथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् ते तं भुक्त्वा स्वर्गलोकं विशाल क्षीणे पुण्ये मर्त्यलोकं विशन्ति क्षण्ये पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना एवं त्रये धर्मममुप्रपन्नात् तथागतं कामकामा लभन्ते तथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति स्वर्गलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना एवं त्रये धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते तथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् एतं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति पुण्ये पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना एवं त्रये धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् ते तं भुक्त्वा स्वर्गलोकं विशालम् छिन्ने पुण्ये मर्त्यलोकं विशन्ति क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना एवं त्रयी धर्ममनुप्रपन्ना तथागतं कामकामा लभन्ते तथागतं कामकामा लभन्ते साथ में ते तं भुक्त्वा स्वर्गलोकं विशालम् छिन्ने पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना तथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना तथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति
एवं त्रयी धर्ममनुप्रपन्ना यथागतं कामकाना लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोके विशन्ति एवं त्रयी धर्ममनुप्रपन्ना यथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना यथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं छिन्ने पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना यथागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ता स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भुक्त्वा स्वर्गलोकं विशालं
शीर्णे पुण्ये मर्त्यलोकं विशन्ति एवं त्रये धर्मणुप्रपन्ना गतागतं कामकामा लभन्ते ते तं भोक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रये धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो माम् चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो माम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् साथ में अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं योगक्षेमं वहाम्यहम् चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते
तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपास तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं अनन्याश्चित् यन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः उपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं क्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् अनन्याः चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् मोघाशा मोघकर्माणो मोघया न विचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतानि आदिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्ते तश्च मां भक्ता नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधाहं सौसदम् मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं हुतं पिताहमस्य जगतो माता धाता पितामहः वेद्यं पवित्रमोङ्कारं ऋक्सामायजुरेव गतिर्भर्ता प्रभु साक्षी निवासः शरणं सुहृत् प्रभवा प्रलयस्थानं निधानं बीजम् अव्ययम् तपाम्यहमहं वर्षं गृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्तलोकं विसन्ति एवं त्रये धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् मोघासा मोघकर्माणो मोघज्ञानाविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा स्वतो मुखम् अहं क्रतुरहं यज्ञः स्वदाहमहमौषधं मन्त्रोऽहमहमेवाज्ञम् अहं रग्निरहं अहं हुतं
पिता हवस्य जगतो माता धाता पितामह वेदं पवित्रम् ओंकार ऋक्सामाय जुरेव च गतिर्भर्ता प्रभो साक्षे निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययं तपाम्यहमहं वर्षां निग्रह सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमपाः पूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशालम् गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यायुक्तानां योगक्षेमं वहाम्यहं मोघासामोघकर्माणो मोघज्ञानाविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता नमस्यन्तश्च मां भक्ता नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्येन यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बोधा विश्वतो मुखम् अहक्रतुरहं यज्ञः स्वधाहमहमौषधं मन्त्रोऽहमहमेवाज्यम् अहम् अग्निरहं हुतं पिता हवस्य जगतो माता धाता पितामह वेदं पवित्रमोङ्कार ऋक्सामाय जुरेव च गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजम् मव्ययम् तपाम्यहमहं वर्षं निग्रहणामि सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्य मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यस साध्य सुरेन्द्रलोकम् अश्नन्ति दिव्य ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रये धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याः चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः